श्री लक्ष्मी नारायण स्तोत्र। ॐ श्री गणेशाय नमः। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यरषाणि पालै नारायणो यत् विभाति लक्ष्म्याम्। आत्रेय गोत्राम्बुधिपूर्णचन्द्रेः आचारशीले रभितो वरिष्ठे आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहेव लक्ष्म्या। श्री वैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सत्संप्रदाया वनबद्धदीक्षा त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीय सेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदिभोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नाम रूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेय गोत्रैकजनी प्रकृष्टः द्विजाद्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किम्। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतो ग्रहारः विश्वप्रसिद्धो प्यधुना त्वयैव। काञ्चुत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकः अत्यन्वयाया न्वयविद्वदग्र्ये सुस्वध्वरेरध्वरवेदिदीप्रे। श्रीवादिहंसां बुधसूरिवर्य वंशावतंसेः किल विप्रवर्यः श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तो ग्रहारो ह्यर्षाणि पालै। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व। यमापयं प्राह्वयति स्मरिष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे। कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष्य स्वसुधा कटाक्षात्। कल्याणकुल्या मृतवाहिनी स्यात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनि वर्धमानो दभ्रं परम धाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्धवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि। पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत् पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतु देवः समाराधन सम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्यन्ववाये जनिमेत्य सेवा रतेन मावा सरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतन निर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यरषाणि पालै नारायणो यत् विभाति लक्ष्म्याम् आत्रेय गोत्राम्बुधिपूर्णचन्द्रेः आचारशीले रभितो वरिष्ठे आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहेव लक्ष्म्या। श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सत्संप्रदाया वनबद्धदीक्षा त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीय सेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदिभोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नाम रूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेय गोत्रैकजनी प्रकृष्टः द्विजाद्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किम्। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चुत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल या यजूकः अत्यन्वयान्वयविद्वदग्र्ये सुस्वध्वरेरध्वरवेदिदीप्रे श्रीवादिहंसां बुधसूरिवर्य वंशावतंसेः किल विप्रवर्यः श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो ह्यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व। यमापयं प्राह्वयति स्मरिष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनि वर्धमानो दभ्रं परम धाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्धवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्राम सुनाम धृत्या वसेम नारायण ते कटाक्षे। श्री सूक्त होमेन कृतेन भक्त्या ग्राम समृद्धिं सकलामुपैतु। देव समाराधन संप्रहृष्टः अभीष्टदायी सततं विभातु। अत्यन्ववाये जनिमेत्य सेवा रतेन मावा सरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतन निर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यरषाणि पालै नारायणो यत् विभाति लक्ष्म्याम्। आत्रेय गोत्राम्बुधिपूर्णचन्द्रेः आचारशीले रभितो वरिष्ठे आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहेव लक्ष्म्या। श्री वैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सत्संप्रदाया वनबद्धदीक्षा त्वया प्रदाता जगतां विभान्ति। भाग्यं जगत्यामुपवर्णनीयं त्वदीय सेवा फलमामनन्ति। अस्तोकदिव्या ध्वरवेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत्। इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र। यज्ञो हि नारायण नाम रूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेय गोत्रैकजनी प्रकृष्टः द्विजाद्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः। कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किम्। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था। ततोऽभिजाता वसतो ग्रहारः विश्वप्रसिद्धो प्यधुना त्वयैव। काञ्चुत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल या यजूकः। अत्यन्वयाया न्वयविद्वदग्र्ये सुस्वध्वरेरध्वरवेदिदीप्रे। श्रीवादिहंसां बुधसूरिवर्य वंशावतंसेः किल विप्रवर्यः। श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तो ग्रहारो ह्यर्षाणि पालै। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व। यमापयं प्राह्वयति स्मरिष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनी स्यात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनि वर्धमानो दभ्रं परम धाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्धवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत् पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतु देवः समाराधन सम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्यन्ववाये जनिमेत्य सेवा रतेन मावा सरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतन निर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यरषाणि पालै नारायणो यत् विभाति लक्ष्म्याम् आत्रेय गोत्राम्बुधिपूर्णचन्द्रेः आचारशीले रभितो वरिष्ठे आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहेव लक्ष्म्या। श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सत्सम्प्रदाया वनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीय सेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदिभोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नाम रूपः त्वमत्र भासीति विभावये त्वाम् आत्रेय गोत्रैकजनी प्रकृष्टः द्विजाद्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किम्। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतो ग्रहारः विश्वप्रसिद्धो प्यधुना त्वयैव काञ्चुत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल या यजूकः अत्यन्वयान्वयविद्वदग्र्ये सुस्वध्वरेरध्वरवेदिदीप्रे श्रीवादिहंसां बुधसूरिवर्य वंशावतंसेः किल विप्रवर्यः श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तो ग्रहारो ह्यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व। यमापयं प्राह्वयति स्मरिष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनि वर्धमानो दभ्रं परम धाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण। संविधेयः विधि प्रणीते सुभगे श्वमेधे समुद्धवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतु देवः समाराधन सम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्यन्ववाये जनिमेत्य सेवा रतेन मा सरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतन निर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यरषाणि पालै नारायणो यत् विभाति लक्ष्म्याम् आत्रेय गोत्राम्बुधिपूर्णचन्द्रेः आचारशीले रभितो वरिष्ठे आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहेव लक्ष्म्या। श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सत्संप्रदाया वनबद्धदीक्षा त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीय सेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदिभोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नाम रूपः त्वमत्र भासीति विभावये त्वाम् आत्रेय गोत्रैकजनी प्रकृष्टः द्विजाद्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किम्। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतो ग्रहारः। विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चुत्तरा चोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल या यजोकः अत्यन्वयान्वयविद्वदग्र्ये सुस्वध्वरेरध्वरवेदिदीप्रे श्रीवादिहंसां बुधसूरिवर्य वंशावतंसेः किल विप्रवर्यः श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तो ग्रहारो ह्यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व। यमापयं प्राह्वयति स्मरिष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् योपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनि वर्धमानो दभ्रं परम धाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्धवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत् पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतु देवः समाराधन सम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्यन्ववाये जनिमेत्य सेवा रतेन मा वा सरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतन निर्मितं रक्षितां यागशालां च। दृष्ट्वा तुष्टिं भजेमहि। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यरषाणि पालै नारायणो यत् विभाति लक्ष्म्याम्। आत्रेय गोत्राम्बुधिपूर्णचन्द्रेः आचारशीले रभितो वरिष्ठे आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहेव लक्ष्म्या। श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सत्संप्रदाया वनबद्धदीक्षा त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीय सेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदिभोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नाम रूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेय गोत्रैकजनी प्रकृष्टः द्विजाद्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किम्। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव। काञ्चुत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल या यजूकः अत्यन्वयान्वयविद्वदग्र्ये सुस्वध्वरेरध्वरवेदिदीप्रे। श्रीवादिहंसां बुधसूरिवर्य वंशावतंसेः किल विप्रवर्यः श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो ह्यर्षाणि पालै। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व। यमापयं प्राह्वयति स्मरिष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे। कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष स्वसुधा कटाक्षात्। कल्याणकुल्या मृतवाहिनीशात्। योपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनि वर्धमानो दभ्रं परम धाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्धवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि। पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे। श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतु देवः समाराधन सम्प्रहृष्टः अभीष्टदायी सततं विभातु। अत्यन्ववाये जनिमेत्य सेवा रतेन मावा सरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतन निर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यरषाणि पालै नारायणो यत् विभाति लक्ष्म्याम्। आत्रेय गोत्राम्बुधिपूर्णचन्द्रेः आचारशीले रभितो वरिष्ठे आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहेव लक्ष्म्या। श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सत्संप्रदाया वनबद्धदीक्षा त्वया प्रदाता जगतां विभान्ति। भाग्यं जगत्यामुपवर्णनीयं त्वदीय सेवा फलमामनन्ति। अस्तोकदिव्या ध्वरवेदिभोग्ये जाने ग्रहारे तव भाग्यमेतत्। इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र। यज्ञो हि नारायण नाम रूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेय गोत्रे कजनी प्रकृष्टः। द्विजाद्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः। कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किम्। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था। ततोऽभिजाता वसतो ग्रहारः विश्वप्रसिद्धो प्यधुना त्वयैव। काञ्चुत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल या यजूकः। अत्यन्वयाया न्वयविद्वदग्र्ये सुस्वध्वरेरध्वरवेदिदीप्रे। श्रीवादिहंसां बुधसूरिवर्य वंशावतंसेः किल विप्रवर्यः। श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तो ग्रहारो ह्यर्षाणि पालै। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे। पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्स्व। यमापयं प्राह्वयति स्मरिष्टो वरप्रदो वारणशैलमूर्ध्नि। देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे। कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं। क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष्य स्वसुधा कटाक्षात्। कल्याणकुल्या मृतवाहिनीशात् योपः समुच्छा यमुपेतु भूयः। त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्चीघटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः। यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि। दभ्रेतरे धामनि वर्धमानो दभ्रं परम धाम समाश्रितोऽसि। अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः। विधि प्रणीते सुभगेष्वमेधे समुद्धवन श्यामलः व्यवाहः। अस्तोकभोग्या ध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः। कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना। जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि। पूतो ग्रहारो मखजालकृत्या पूतास्थली सत् पदरेणुपूर्णा। पूता वयं ग्रामसुनामधृत्या वसेम नारायण। नारायण ते कटाक्षे श्रीसूक्त होमेन कृतेन भक्त्या ग्राम समृद्धिं सकलामुपैतु देव समाराधन संप्रहृष्टः अभीष्टदायी सततं विभातु अत्यन्ववाये जनिमेत्य सेवा रतेन मा वा सरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतन निर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यरषाणि पालै नारायणो यत् विभाति लक्ष्म्याम् आत्रेय गोत्राम्बुधिपूर्णचन्द्रे आचारशीले रभितो वरिष्ठे आशास्यमानः परभक्तियुक्तः नारायणो भाति सहेव लक्ष्म्या। श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सत्संप्रदाया वनबद्धदीक्षा त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीय सेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदिभोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नाम रूपः त्वमत्र भासीति विभावये त्वाम् आत्रेय गोत्रैकजनी प्रकृष्टः द्विजाद्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किम्। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतो ग्रहारः विश्वप्रसिद्धो प्यधुना त्वयैव काञ्चुत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकः अत्यन्वयान्वयविद्वदग्र्ये सुस्वध्वरेरध्वरवेदिदीप्रे श्रीवादिहंसां बुधसूरिवर्य वंशावतंसे किल विप्रवर्यः श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तो ग्रहारो ह्यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या। चिराय नारायण सन्निधत्स्व। यमापयं प्राह्वयति स्मरिष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् योपः समुच्छायमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनि वर्धमानो दभ्रं परम धाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्धवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि। पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत् पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतु देवः समाराधन सम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्यन्ववाये जनिमेत्य सेवा रतेन मावा सरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतन निर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि।